नारायणं नमस्कृत्यम् नरं चैव नरोत्तमं देवीम् सरस्वतीम् व्यासं ततो जयमुदीरयेत् ओ अथ सकल सौभाग्यदायक श्रीविष्णुसहस्र नाम शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्न ध्यायेत् सर्व यस्य द्विरद वक्त्राद्यः वारिशद्यः परशतम् विघ्नम् निघ्नन्ति सततम् विश्वक्सेनम् तमाश्रये व्यासम् वसिष्ठ शक्तेः पराशरात्मजम् वन्दे शुकतातम् तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरण मात्रेण जन्म संसार विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे विष्णवे नमो विष्णवे प्रभविष्णवे